तारानायक शेखराम स्थितमुपीम गवापीन वक्षोरुहाम। पानिभ्या मलिपूर्ण रत्न चशकम् रत्त्राम् भीप्रधीम। सौम्याम् रत्म् गठस्थरक्स्थचरणाम। ध्यायत्रामं ीं वाक्षोरुहाणिभ्या मलिपूर्णरत्नचकं सौम्यां रत्नस्वचरणां त्वयामम्बिका इन्धूरारुणविग्रहां त्रिनयनां वाणिक्यणिकुलीश्वर तारानायकशेखशां स्थितमुसीं वापीनपक्षोरुहा

ौम्यां रघटसरणां ध्यायेतायामम्बिकां सिन्धूरारुणविग्रहां त्रिनयनां वाणिक्यणिलिस् पुरस्परनायकशेखरां स्थितमसीं वा पाणिभ्या मलिपूर्णरत्नचषकं सिन्धूरारुणविरुहां त्रिनयनां माणिक्यमूलीस्पुरस्तारायकशेखरां स्थितमुखीं वापीनवक्षोरुहाम् पाणिभ्या मलिपूर्णरत्त चषकं रक्तवलं भीप्रतीं सौम्यां रत्याघटस्थरस्तचरणां ध्याये त्वया मम्लिकां सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यणिलीस्फुरस्तारानायकशेखरां स्थितमुखीं वा पीनपक्षोरुहां पाणिभ्या मलिपूर्णरत्त चषकं रक्त

सौम्यां र्यां ध्यायेधूरारुणविग्रहां त्रिनयनां वाणिक्यणि सारानायकशेखरां स्थितमसीं वाक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तं प्रतीं सौम्यां रद्वरस्वचरणां ध्यायेतायां

सौम्यां रघटस्वक्तचरणां तयामम्बिकाम् त्रिनयनां माणिक्यमौलीस्पुरस्पुरस्तारानायकशेखरां स्थितमुसीं वाक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रकोद्रलं भिव्रतीं सौम्यां रघटस्वरक्तचरणां ध्यायेतयामम्बिका ूरारुणविग्रहां त्रिनयनां माणिक्यमुलीस्फुरस् तारानायकशीक्षां स्थितमसीं वा पीनपक्षोरुहां पाणिभयामलिपूर्णरत्नचषकं रक्तज्जलं पीडतीं सौम्यां रत्नभटस्थ क्षूरुहां वाणीभ्यामलिपूर्णरत्नचकं रामं विकमाधूरारुणविग्रहां त्रिनयनां वाणिक्यणिलेस्पुरस्पुर सारानायकशेखरां स्थितमसीं ग्वापीनपक्षोरुहां म्बिका सिन्धूरारुणविग्रहां त्रिनयनां माणिक्यनिलीस्पुरस्तारानायकशेखरां स्थितमसीं वापीनक्षोरुहां पाणिभ्यामलिपूर्णरत्नचषकं रक्तोलं भिप्रदीं सौम्यां रत्नकटस्वरस्वचरणां ध्यायेतायामम्बिकाम्

ನಿಮ್ಮ ಅನಿಸಿಕೆಗಳನ್ನು ಕಮೆಂಟ್ ಮಾಡಿ ಹಾಗೂ ವಿಶ್ವರೂಪದರ್ಶನ ಚಾನೆಲನ್ನು ಮರೆಯದೆ ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಪ್ರೋತ್ಸಾಹಿಸಿ ಮುಂದಿನ ವಿಡಿಯೋದಲ್ಲಿ ಭೇಟಿಯಾಗೋಣ ಧನ್ಯವಾದಗಳು ಲೋಕ ಸಮಸ್ತ ಸುಖಿನೋ ಭವಂತು ಸಕಲ ಸನ್ಮಂಗಳಾನಿ ಭವಂತು